ॐ मेधां मे वरुणो ददातु मेधाम् अग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मेधां धाता ददातु मे। ॐ शान्ति शान्ति शान्तिः। ओम परम पूज्यानाम योग ऋषिणाम श्री गुरुवर्याणाम परम श्रद्धेयानाम आयुर्वेद शिरोमणीनाम श्री आचार्य वर्याणाम सूक्ष्मोपस्थितिम सादरम प्रणमामः। अत्र समागतानां प्राच्य विद्यासंकायाध्यक्षाणां पूज्य मातृवर्याणां पादपंकजेषु सादरं नमस्कुर्मः। एवं च अत्र उपस्थितान् सर्वान् आचार्यान् छात्रान् छात्रांश्च सादरं हार्दिकम् अभिनन्दनं व्याहरामः। अत्र इकोझल् इत्यस्मिन् सूत्रे झलादिसन् इति अस्य पदस्य कित्वं किमर्थम् इतीदं विषयम् अधिकृत्य शास्त्रचर्चां कुर्मः। सूत्रस्य विषये किञ्चित् वदामि। अष्टाध्याय्यां प्रथमाध्याये द्वितीये पादे इकोझल् इति नाम सूत्रमस्ति। अत्र रुद्विदमुषग्रही स्वपि प्रच्छसंश इत्यनेन सूत्रेण सन् इति अनुवर्तते। असंयोगाल्यट् कित् इत्यनेन सूत्रेण कित् इति पदम् अनुवर्तते। अतः सूत्रार्थो भवति इगत्तात् धातोः परो झलादि सन् किद्वद् भवति। अत्र अस्माभिः जिज्ञास्यते यत् इको झल् इत्यस्मिन् सूत्रे झलादि सन् किमर्थम्। अत्र झल् सन्ः विशेषणं वर्तते। अतः विशेषणत्वात् येन विधिस्तदन्तस्य इत्यनेन सूत्रेण तदन्तविधिः कस्मात् न भवति इति मम जिज्ञासा। यतोहि झलन्तः सन् इति अर्थः स्यात् न तु झलादि सन् इति। अस्तु महोदय, अत्र भवतां प्रश्नः यत् अत्र झलन्तः इत्येवं रूपः अर्थः स्यात् न तु झलादिः। अत्र उच्यते उपरि एकं सूत्रं वर्तते वृद्धिर्यस्य अचामादिस्तद्वृद्धं, ततः वृद्धिपदम् अनुवर्तते। तस्मात् वृद्धिपद अनुवर्तनात् अत्र आदिना झल् इति विशेष्यते। तस्मात् झलादि इत्येवं रूपः अर्थः लभ्यते। भवत् उक्तरीत्या अत्र झलन्तः इत्येवं रूपः अर्थः स्यात् तत्र अनेके दोषाः सन्ति। अथ च येन विधिस्तदन्तस्य इत्यनेन तदन्तविधिः कस्मात् न भवति इत्येवं रूपां शङ्कां निराकर्तुम् अत्र आदिपदेन अत्र विशेष्यते, झल् इति विशेष्यते। तेन झलादि रूपः अर्थः अत्र ग्राह्य न तु झलन्तः इति। अस्तु आचार्यः, भवद्भिः प्रतिपादितं यत् वृद्धिर्यस्य चमादिस्तद् वृद्धम् इति सूत्रात् आदिग्रहणम् अनुवर्तते अस्मिन् सूत्रे इको झल् इत्यस्मिन् सूत्रे। तेन झल् विशेष्यते। तस्मात् अर्थो जायते झलादि सन् न तु झलन्त सन् न तु झलादि सन्। मया अत्र पृच्छ्यते यदि तदन्तविधिः पुनः स्यात् तदपि को दोषः। यदा तदन्तविधिः स्यात् तदा अतो लोपः इत्यनेन सूत्रेण अतो लोपे कृते झलन्तत्वं सन् तत्रैव कित्वं स्यात् चिकीर्षिता इत्यादौ। चिकीर्षति इत्यत्र तु न स्यात् अदन्तत्वात्, अतः योगविभागः कर्तव्यः एव। भवद्भिः अत्र इको झल् इति सूत्रं समर्थितं। योगविभागः कर्तव्यः इति न्यायम् अत्र भवद्भिः समर्थितम्। इदानीम् इतोपि शङ्का वर्तते अत्र पदद्वयात्मके इदम् अस्मिन् सूत्रे इको झल् इत्यत्र इक इति धातोः इकस्मरणे इत्यस्य ग्रहणं कस्मात् न भवति इति। अस्तु महोदय, भवतां प्रश्नः यत् अत्र अस्मिन् सूत्रे इक् इति इकस्मरणे इत्यस्य धातोः ग्रहणम् उताहो इक् इति प्रत्याहारस्य। अत्र समाधानरूपेण त्रयः समर्थाः अस्माभिः प्रस्तूयन्ते। तेषु प्रथमः तावत् अस्मिन् व्याकरणशास्त्रे एकः नियमः सर्वत्र प्रवर्तते, सहचरित असहचरितयोः सहचरितस्य विग्रहणं भवति। तेन अत्र झल् इति प्रत्याहारस्य सहचर्यात् इक् इति पदं प्रत्याहारस्य ग्रहणं भवति, न तु इक् स्मरण इत्यस्य धातोः। यतोहि नियमो वर्तते सहचारनियमेन अत्र प्रत्याहारस्य ग्रहणं भविष्यति, तदेव ग्राह्यः। अथ च
द्वितीयः समाधानम् अस्माभिः प्रस्तूयते तदस्ति स्वयं प्रामाणभूतः आचार्यः व्याकरणे तत्र गर्गादिगणे एकः शब्दः पठति तन्नाम जिगीषु शब्दः। यदि अत्र इक् स्मरणे इत्यस्य धातोः ग्रहणं स्यात् तदा जिगीषु शब्दः न सिद्ध्येत्। कथमिति चेदुच्यते इक् इति अस्मात् धातोः पर जयते इत्यस्मात् धातोः परे कित्वं विधीयते। यदि अत्र कित्वं न स्यात् तदा गुणः न भवितुं गुणः स्यात्, परञ्च अत्र गुणः न क्रियते। तेन आचार्यः आचार्यप्रवृत्तिर् इयं ज्ञापयति यत् अत्र प्रत्याहारस्यैव ग्रहणं न तु इक् स्मरणे इत्यस्य धातोः। इतोपि एकं प्रमाणं वर्तते, तत् अस्ति इतो अग्रे एकं सूत्रं वर्तते हलन्ताच्च इति। तस्य अर्थो भवति इकः समीपो यो हल् तदन्तात् धातोः परो झलादिशन् कित्वद् भवति। यदि अत्र इक् स्मरणे इत्यस्य धातोः ग्रहणं क्रियते चेत् तत्र अस्य अर्थः न भवितुं शक्नोति, तथा च सूत्रम् अघटमानं स्यात्, निरर्थकमेव स्यात्। तथा हि नैके प्रयोगाः अनेन व्याहताः भविष्यन्ति। अतः अत्र इक् स्मरणे इत्यस्य ग्रहणं न कार्यम्, अथ च इक् इति पदेन प्रत्याहारः एव ग्राह्यः। अस्तु आचार्यः, भवद्भिः प्रतिपादितम् इको झल् इत्यत्र इक इति पदं धातुः आहोषित प्रत्याहारः विधै प्रमाणैः भवद्भिः प्रतिपादितं। किञ्चित् अग्रे सरामः। इगन्तात् उत्तरस्य सनः कित्वं किमर्थं विधीयते? इको झल् हलन्ताच्च इति एकम् एव योगः कर्तव्यं। किमर्थं योगविभागः क्रियते इति? एकम् एव सूत्रं पठितव्यम्। इको झल् हलन्ताच्च इति भवताम् आशयः। अत्र उच्यते सार्वधातुक आर्धातुकयोः इति अनेन सूत्रेण गुणः भवति। प्राप्तस्य गुणस्य इको झल् इति कित्वात् किङ्गति च इति सूत्रेण किङ्गित् निमित्तको गुणो बाध्यते। अतः इकः उत्तरस्य झलादि सन् कित्वं विधीयते। अतः योगविभागः कर्तव्यः एव। भवतां पुनरत्रैव इको झल् इति सूत्रं समर्थितम्। अस्माभिः इदानीमपि उच्यते यत् अत्र इको झलन्ताच्च इति एकमेव योगं कर्तव्यं। किमर्थमिति चेत् अत्र भवद्भिः प्रतिपादितं चिचिषति इत्यादौ पूर्वं यतोहि अत्र गुणः प्राप्नोति, यतोहि अज्जयनगमांसनि इति पूर्वं प्राप्तं, परत्वात् गुणः प्राप्नोति सार्वधातुकार्धातुकयोः। परन्तु अस्माभिः अत्र उच्यते यत् दीर्घत्वे कृतेपि सति यत्र गुणः स्यात् ततः दीर्घत्वम् अनर्थकमेव स्यात्। अतः अस्माभिः पुनरत्र गुणं न क्रियते। ततः एवमेव स्थितम्। इको झल् इति मा कुर्वन्तु। अज्जनगमांसरेण इत्यनेनैव गुणः विहन्यते एव। अस्तु महोदयः, अत्र एवं न द्रष्टव्यम्। अत्र एवमस्ति, यदि भवान् उच्यते अत्र गुणः कर्तव्यः तर्हि दीर्घः कर्तव्यः। करोतु नाम दीर्घं नास्ति बाधः। चिचिषति तुष्टुषति इत्यादिषु प्रयोगस्थलेषु भवद्भिः दीर्घः क्रियते चेत् अस्माकं पक्षः सुरक्षितः वर्तते। कथमिति चेत् अत्र कृतेपि दीर्घत्वे इगन्तत्वात् अङ्गस्तु पुनः इगन्तः एव वर्तते। तर्हि सार्वधातुकार्धातुकयोः इत्यनेन सूत्रेण इगन्तस्य अङ्गस्य गुणः भवति। तेन गुणः स्वयं भविष्यति एव। कृतेपि दीर्घत्वे पुनः गुणः भविष्यति, यतोहि शास्त्रं नाम आवर्त्यमानं प्रयोग अभ्युदयाय भवति। तथा च सति अत्र पुनः दीर्घत्वं भविष्यति चेत् गुणः न भविष्यति, गुणो भविष्यति, दीर्घत्वं न भविष्यति। तदर्थम् अस्माभिः इगन्तात् धातोः परो झलादिशनं कित्वं कर्तव्यं, योगविभागश्च कर्तव्यः। आम् महोदय, भवद्भिः यदुक्तं कृते च दीर्घत्वे तत्र झलादिशन् अस्ति, कित्वं कर्तव्यमस्ति। परन्तु कृते च दीर्घत्वे पुनर्गुणदोषवारणाय सनः कित्वं भवेदेव, परन्तु तन्न शोभनं। किमर्थं? यदि दीर्घवचन सामर्थ्यात् यदि पुनः गुण भवति तर्हि सूत्रस्य अनर्थक्यम् आपद्यते। तथा एवं च उक्तमपि शास्त्रे शास्त्रप्रवृत्तिपूर्वकाद्धि प्रयोगात् अभ्युदयो भवति। तथा च शास्त्र एवं नास्ति, शास्त्र संस्कृत प्रयोगात् तत्र धर्मो जायते। अतः दीर्घवचनं सामर्थ्यं यदि अस्ति अत्र अस्मिन् सूत्रे तर्हि गुण एवं न भवति। भवद्भिः यत् प्रोक्तं दीर्घशास्त्रस्य अनर्थक्यं मा भूत् इति गुणो न भविष्यति इति तन्न समीचीनं। बोलते हर्ष्वानां शास्त्राणां हर्ष्वानां धातूनां दीर्घारंभ सामर्थ्यात् गुणो न भविष्यति इति तु समीचीनं, परन्तु दीर्घाणां धातूनां तो गुणः स्यादेव, न तु
न च तेषां धातूनां दीर्घत्वम् उच्यते यथा निनिशति लुलुशति इत्यत्र सनो अकित्वात् गुणः स्यात्। दीर्घाणां धातूनां दीर्घत्ववचने न किञ्चित् प्रयोजनं यथा लोके अपि दृश्यते न हि भुक्तवान् पुरुषः पुनर्भुङ्क्ते। अतः इकः उत्तरस्य झलादि सन् कित्वं विधानमेव। नैतद् युक्तमस्ति अत्र। किमर्थमयुक्तमिति चेत् अत्र लोके एवमपि दृश्यते योऽपि भुक्तः योऽपि मनुष्यः भुक्तः सः पुनरपि भुञ्जानः दृश्यते। तद् यथा भोजनविशेषादिकं वर्तते रसगोलकादिकं पुनरपि प्रवृत्तिर्भवति भुक्ते सति अपि। तस्मात् अत्रापि सामर्थ्यात् दीर्घस्य प्रसक्तिरत्र अस्ति। तस्मात् अत्र पुनः दीर्घत्वं भविष्यति। दीर्घत्वे कृतेपि सति अत्र गुणः स्यात् चेत् अत्र सामर्थ्यं या सामर्थ्यस्य उक्तिरस्ति सा अत्र न घट्यते। यतोहि अत्र भगवता भाष्यकारेण प्रतिपादितमेव। भगवता भाष्यकारः अद्यत्वे प्रमाणभूत आचार्य अपि अस्ति अस्माकं मध्ये। तेन न किञ्चित् अयुक्तं कथितमस्ति। तत्र सर्वथा तदनुवचनेन अत्रापि दीर्घत्वेन भवितव्यं। दीर्घत्वे सति नार्थः इको झल् इति सूत्रेण। पूर्वमेव यदुक्तम् इको झल् हलन्ता च इति अस्माभिः तदेव अवस्थितं। न भवतामत्र इको झल् इति पृथग् यो विभागः कर्तव्यः इति। महोदयः, अत्र योगविभागस्तु कर्तव्य एव। कथमिति भवतां प्रश्नो वर्तते यत् सामर्थ्यादि पुनर्भाव्यं यथा भोजनविशेषात् शिल्पीविशेषाद्व। तद्वद् अत्रापि यथा भवदुक्तरीत्या तु अस्माकं पक्षः एव सिद्ध्यति। कथमिति चेत् यथा भवान् उक्तवान् यत् अज्झन्गमांसनि इत्यनेन सूत्रेण दीर्घत्वे कृते दीर्घत्वं क्रियते यतोहि सा बाधकमस्ति। तद्वद् अत्रापि चिकीर्षति जिहीर्षति इत्यमादिषु प्रयोगेषु स्थलेषु अपि तत्र ऋदित्वमपि प्राप्नोति, तस्यापि बाधा स्यात्। तथा च सति चिकीर्षति जिहीर्षति इत्यमादयः प्रयोगाः न संसिद्धेयुः। तदर्थम् अस्माभिः इकः परस्य सनः कित्वं विधातव्यं योगविभागश्च कर्तव्यः एव कर्तव्यः। भवद्भिः यत् प्रोक्तं तन्न समीचीनं। यतोहि रित् इति धातु इत्यनेन सूत्रेण इत्वं न भवति, एवं नास्ति। यत् किमर्थं नास्ति? रित् इति धातु इत्यनेन सूत्रेण इत्वं तु भवति एव। किमर्थम्? एका पङ्क्तिर्वर्तते भाष्यकारेण, यं विधिं प्रति शास्त्र अनर्थक उपदेश अनर्थक स विधिर्बाध्यते, तथा च यस्य तु विधेस्तदेव निमित्तं न असौ विधिर्बाध्यते। अर्थं किमस्ति? यदि दीर्घ विधिं भवति तो दीर्घ उपदेशः गुणविधिं बाध्यते, न तु इत्वविधिं। भवान् यदुक्तवान् अच्छन्गमांसनि इति सूत्रेण गुण एव बाध्यते न तु ऋदित्वम् इति। एवमपि न शङ्का आशङ्कनीया। अत्र उच्यते हर्ष्वाणाम् अवश्यकृते दीर्घत्वे ऋदित्वं प्राप्नोति। अतः तेषां बाधकं नास्ति, साधकम् एव भवति। परन्तु दीर्घाणां तितिर्षति इत्यादौ त्रिप्लवनसन्तरणयोः तत्र तु बाधकमेव, न च तेषां धातूनां ऋदित्वं दीर्घत्वम् उच्यते। अतः इकः उत्तरस्य सनकित्वं विधातव्यमेव, योगविभागश्च कर्तव्यः एव। तत्तु समीचीनम् आचार्यः, किन्तु अत्र उच्यते दीर्घाणां न कृते दीर्घः। दीर्घाणाम् अवश्य कृते दीर्घत्वे ऋदित्वं प्राप्नोति। इत्व उत्वभ्यां गुणवृद्धि भवतो विप्रतिषेधेन इति वाक्येन परत्वात् दीर्घाणामपि गुणः प्राप्नोति। तद्वादनार्थं तेषां ह्रस्वाणामपि दीर्घत्वं वक्तव्यमेव। तस्मात् सर्वत्र दीर्घेषु ह्रस्वेषु च दीर्घवचन सामर्थ्यात् तत्र दीर्घेषु ह्रस्वेषु च दीर्घवचन सामर्थ्यात् गुणो न भविष्यति। अतः नार्थ इको झल इति सन्कित्वेन। अस्ति अर्थः महोदय। एवं तर्हि भवद्भिः यत् प्रतिपादितं तेन ज्ञायते। अत्र तु अस्य प्रयोजनं नास्ति, परञ्च णिलोपस्तु तत्र प्रयोजनं। यत्र जीप्सति एकः प्रयोगः तत्र भवति, जीप्सति ज्या धातोः णिजन्तात् सनि जीप्सति इति रूपः भवति। तत्र अज्झन्गमां सनि इति सूत्रं वर्तते। तत्सूत्रं चिचीषति इत्यादिषु प्रयोगस्थलेषु सावकाशम्, अथ च ऋति किं नाम ऋण्यण् इति सूत्रं
एतदपि कारणाहारणा इत्यमादिषु प्रयोगस्थलेषु सावकाशम् अत्र जीप्सति इत्यत्र उभयं प्राप्नुतः तत्र किं कर्तव्यं भवदुक्तरीत्या तु अध्यनगवांशन इत्येव भवितव्यं यदि अध्यनगवांशन इति क्रियते चेत् ण्यर् इत्यनेन लोपः न स्यात् असति लोपे जीप्सति इति लोपः न सिद्ध्येत् तदर्थम् अस्माभिः इकः परस्य सनाकित्वं विधातव्यम् अतः यद् आचार्यैः आचरितं तदेव अस्माकं ग्राह्यम् एवं प्रकारेण एतत् कर्तव्यं यद् इकः परस्य सनाकित्वं विधातव्यम् अस्य योगविभागो अपि कर्तव्यः एव कर्तव्यः। ओम शांति शांति शांति। चलो जोरदार अभिनंदन एक बार सभी का। स्वामी जी किमपि प्रष्टव्यमस्ति? एकदा पूर्वं यदा पूर्वपक्षिणा यदुच्यते तत्र तस्मिन् एतदेवं भवति अकृतकारी खलुपि शास्त्रं भवति यदा तस्य समाधानम् अग्रे प्रदयिष्यते महाभाष्यकारेण पूर्वं तु शङ्कावादिना एवम् उच्यते यद् अग्निना अदग्धं तदेव दहति यद् पूर्वमेव दग्धं तदेव दहति न तु दग्धमाने सति पूर्वं न दहति पश्चात् न दहति। अत्र भाष्यकारेण समाधानं दीयते एवमपि प्रवृत्तिर्दृश्यते सूत्रेषु कृतकारी खलुपि शास्त्रं पर्जन्यवदिति परिभाषा चापि वर्तते पर्जन्यवदीह लक्षणप्रवृत्तिः लक्षणं नाम किं सूत्रमिति तस्मादत्र यावद् ऊनं वा पूर्णं वा सर्वत्र अभिवर्षति एवमेव अत्रापि व्याकरणे दीर्घत्वे कृतेऽपि सति पुनर्दीर्घत्वं भविष्यति ओम न काचित् आशंका। तो जो विषय हम बहुत पक्का करवाना चाह रहे हैं अपने बच्चों का तो ये आप भी अपनी कक्षा में हर सोमवार को या तो नहीं तो एक सोमवार छोड़ के अगले सोमवार को तो जरूरी है कंपलसरी 15 दिन में एक बार शास्त्रार्थ करवाना। तो उससे एक तो बोलने का अभ्यास हो जाएगा और वो विषय भी उपस्थित होते हैं। जब हम किसी विषय के ऊपर चर्चा करते हैं तो नई शिक्षा नीति भी यही चाहती है और ये हमारी अति प्राचीन परंपरा भी है। प्राचीन काल में तो शास्त्रार्थ होते ही थे ना विद्या वैदुष्य को लेके और बीच बीच में ये व्याकरण वाले किसी मंत्र को लेकर के उसमें ये स्वर क्यों आया, ये स्वर नहीं हो, ये अनुदात्त नहीं हो कि उदात्त होता तो क्या होता, किस सूत्र से उदात्त हुआ किस, तो वो और थोड़े रोचक प्रसंग भी ऐसे खास मंत्रों को लेकर के जो बहुत प्रसिद्ध हैं तो उसके ऊपर भी थोड़ा पुरुषार्थ करें आप। चलो बहुत साधुवाद, एक बार अभिनंदन सभी का।